परमेश्वरे दासीभूत समस्त देव वनिता लोकैक दीपाङ्कुरा श्रीमन्मन्द कटाक्ष लब्ध विभव ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्य कुटुम्बिनीं सरसिजां वन्दे मुकुन्द प्रियां मातर्नमामि कमले कमलायदाक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरि लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्रिकालं यौजवेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं।